ॐ द्रां द्रीं ह्रीं सौः ॐ क्लां क्लूं क्लीं क्लौं क्लः श्रीद्रां दत्तात्रेयाय नमो नमः। ॐ दत्तात्रेय शिरः पातु सहस्राब्देषु संस्थितः भालं पातु अनुसूयया यचन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंसं द्विदलप्रद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मिकः श्रुतिः नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तष्टौ पातु धार्मिकः कपोलावित्रभः पातु पातु आशेषं ममात्मवित् स्वारात्मा षोडशाराब्ज स्थितसात्मा अवताद्गलम् स्कन्दो चन्द्रानुजः पातु भुजो पातु कृतादिभुः जत्रुणी शत्रुजितः पातु पातु वक्षस्थलं हरिः कादिकाण्ठद्वादशार पद्मघो मरुदात्मनः योगेश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरि पार्श्ववर्ती पातु पार्श्वस्थितस्मृतः हठयोगादियोगज्ञ कुक्षे पातु कृपानिधिः डकारादि फकारान्त दशार सरसीरुहे नाभिस्थले वर्तमानो नाभिं बन्ध्यात्मकोऽवतु वह्नि तत्त्वमजो योगे रक्षतान्मणिपूरकं कटिं कटिस्थ ब्रह्माण्ड वासुदेवात्मकोऽवतु बकारादि लकारान्त षट्पत्राबुजबोधकः जलतत्त्वमजो योगे स्वाधिष्ठानं ममावतु सिद्धासनसमासीन उरु सिद्धेश्वरोऽवतु वादिशान्त चतुष्पत्र रसोरुहनिबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रहे पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पातु अवधूतेन्द्र पातवघ्रीं तीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः चर्मचर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मज्जा मज्जात्मकोऽवतु अस्थिनेस्तिरधिः पायान् मेधां मेधां प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिम् अहङ्कारं वृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीश पातु ज्ञानेन्द्रियाण्यजः बन्धूना बन्धुकत्तमपायात् शत्रुभ्यः पातु शत्रुजत ग्रहारावधनक्षेत्र पुत्रादीन् शङ्करोऽवतु भार्यां प्रकृविदः पातु पश्वादीन् पाशुषार्भृत प्राणान् पातु प्रधानज्ञो भक्षादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पातु अग्नेयां मखात्मकः याम्या धर्मात्मकः पातु नैऋत्यां सर्ववैर्हृत वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कुबेर्यां धनतः पातु पातु ईशान्यां महागुरुः ऊर्ध्वं पातु महासिद्ध पातु अधस्ता जटाधरः रक्षाहीनं तुजस्थानं रक्षतु आदिमुनीश्वरः एतन्मे वज्रकवचं यः पठे शृणुयादपि वज्रकाय चिरञ्जीवी दत्तात्रेयो महद्भुवं त्यागे भोगे महायोगे सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोर्यवर्तते इक्तत्वान्तर्दते योगे दत्तात्रेयो दिगम्बरः दलादलोऽपि दब्जपत्वा जिन्मुक्तः स वर्तते भिल्लो दूरश्रवा नाम तदानीं श्रुतिवानिदम्
सखृत्वमन्नमात्रेण वज्राङ्गो भवदप्स्यसो इदित्तवज्रकवचं दत्तात्रेयस्य योगिनः श्रुत्वा शेषं शम्भुमुखात् पुनरप्यः पार्वती एतत् कवचं महात्म्यं वद विस्तरतो मम कुत्र केन कदा जाप्यं कियज्जाप्यं कथं उवाच शम्भुस्तत्सर्वं पार्वत्या निविजोदितं शृणु पार्वती वक्ष्यामि समाहितमनाविलं धर्मार्थकाममोक्षाणाम् इदमेव परायणम् इत्यश्वरथपादादि सर्वेश्वर्यप्रदायकम् पुत्रमित्रकलात्रादि सर्वसन्तोषसाधनं वेदशास्त्रादिविद्यानां निधानं परमं हि तथा सङ्गीतशास्त्रसाहित्य सकवित्वविधायकं बुद्धिविद्यास्मृतिप्रज्ञाम् अतिप्रौढप्रदायकं सर्वसन्तोषकरणं सर्वदुःखनिवारणं शत्रुसंहारकं शीघ्रं यशकीर्तिविवर्धनम् अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मत्तक्षरोरागाश्च विशन्त्योर्यमहोरगाः अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मातक्षरोरागाश्च विशन्त्योर्यमहोगराः अष्टादशगुष्टानि गुल्मानि अष्टविधान्यवे अशीवार्ताररोगांश्च चत्वारिंशत्पेतिकाः विशन्तिष्मेषरोगांश्च क्षयचातुर्दतायतः मन्त्रयन्त्रकदोराज्ञात् कल्पतन्त्रानिर्मिताः ब्रह्मराक्षसवेताल कुष्माण्डादिग्रहोद्भवाः सङ्ग्रागदेशकालास्तान् तापत्रयसंस्थिताः नवग्रहसमुद्भूता महापातकसम्भवाः सर्वे रोगा प्रणश्यन्ति सहस्रात् वर्तनात् ध्रुवम् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुत्वहि अपमृत्युर्वज भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रभवे भवेत् आयुद्वहेत अपामृत्युर्जयो भवेत् आयुतात्रितजाच्चैव खेचरत्वं प्रजायते सहस्रायुतवर्त्वात् सर्वकार्याणि साधयेत लक्षावृत्त्या कार्यसिद्धि भवेत्येन संशयः वृषवृक्षस्य मूलेषु तिष्ठन् वै दक्षिणामुखः कुरुते मासमात्रेण वैरिण्यं विकलेन्द्रियम् औदुम्बरतयोर्मूले वृद्धिकामितजाप्यते श्रीवृक्षमूले श्रीकामे त्रिदेशान्तिकर्मणि ओजस्कामो अश्वत्थमूले श्रीकामे सहकारके ज्ञानार्थी तुलसीमूले गर्भगृहे सुरार्धिभिः धनार्थीभिरस्तु क्षुप्रेद्रे पशून् कामे तिष्ठगोष्ठते देवालये सर्वकामे तथा काले सर्वदर्शितं नाभिमात्रे जले स्थित्वा भानु औलोक्यजो जपेत युद्धे वा शास्त्रवादे वा सहस्रेण जयो भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रे कवचं पठेत ज्वरा अपस्मार कुष्ठादि तापज्वरनिवारणं यत्र यस्ता स्थिरं यद्य प्रसन्नं तनिवर्तते तेन तत्र हि जप्तव्यं ततः सिद्धिर्भवेत् ध्रुवम् अयुक्तान् हि शिवो गोजेर्रहस्यं परमं शुभं यः कटेत् वज्रकवचं दत्तात्रेयो समे भवेत् एवं शिवेन कथितं हिमत्सोऽसूत प्रोक्तकम् दलादमुनये अत्रे सुतेने पूर्वजः कोऽपि अपि वज्रकवचं पठति इह लोके दत्तोमश्नारति योगेश्वराश्चिराजयुः द्रां दत्तात्रेयाय नमो नमः। ॐ द्रां द्रीं श्रीं सौः ॐ क्लां क्लूं क्लीं क्लौं क्लः श्रीद्रां दत्तात्रेयाय नमो नमः। ॐ दत्तात्रेय शिरः पातु सहस्राब्देषु संस्थितः भालं पातु अनुसूयया यचन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंसं द्विदलप्रद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मिकः श्रुतिः नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु
दन्तष्टौ पातु धार्मिकः कपोलावित्रभः पातु आशेषं ममात्मवित् स्वारात्मा षोडशाराब्ज स्थितसात्मा अवताद्गलम् स्कन्दो चन्द्रानुजः भुजो पातु कृताधिपुः जत्रुणी शत्रुजितः पातु वक्षस्थलं हरिः कादिकाण्ठद्वादशार पद्मघो मरुदात्मनः योगेश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरे पार्श्ववर्ती पातु पार्श्वस्थितस्मृतः हठयोगादियोगज्ञ कुक्षे पातु कृपानिधिः डकारादि फकारान्त दशार सरसीरुहे नाभिस्थले वर्तमानो नाभिं बन्ध्यात्मकोऽवतु वह्नि तत्त्वमजो योगे रक्षतान्मणिपूरकम् कटिं कटिस्थ ब्रह्माण्ड वासुदेवात्मकोऽवतु बकारादि लकारान्त षट्पत्राबुजबोधकः जलतत्त्वमजो योगे स्वाधिष्ठानं ममावतु सिद्धासनसमासीन उरु सिद्धेश्वरोऽवतु वादिशान्त चतुष्पत्र रसोरुह निबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रहे पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पातु अवधूतेन्द्र पातवघ्रीं तीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः चर्मचर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मज्जा मज्जात्मकोऽवतु अस्थिने स्थिरधिः पायान् मेधां प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिम् अहङ्कारं हृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीश पातु ज्ञानेन्द्रियाण्यजः बन्धूनाबन्धुकत्तमपायात् शत्रुभ्यः पातु शत्रुजत ग्रहारावधनक्षेत्र पुत्रादीन् शङ्करोऽवतु भार्यां प्रकृविदः पातु पश्वादीन् पाशुषार्भृत प्राणान् पातु प्रधानज्ञो भक्षादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु अग्नेयां मखात्मकः याम्या धर्मात्मकः पातु नैऋत्यां सर्ववैर्हृत वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कुबेर्यां धनतः पातु ईशान्यां महागुरुः ऊर्ध्वं पातु महासिद्ध पातु अधस्ता जटाधरः रक्षाहीनं तुजस्थानं रक्षतु आदिमुनीश्वरः एतन्मे वज्रकवचं यः पठे शृणुयादपि वज्रकाय चिरञ्जीवी दत्तात्रेयो महद्भुवम् त्यागे भोगे महायोगे सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोर्यवर्तते इक्तत्वान्तर्दते योगे दत्तात्रेयो दिगम्बरः दलादलोऽपि दब्जपत्वा जिन्मुक्तः स वर्तते भिल्लो दूरश्रवा नाम तदानीं श्रुतिवानिदम् सख्युर्त्वमन्नमात्रेण वज्राङ्गो भवदप्स्यसो इदित्तवज्रकवचं दत्तात्रेयस्य योगिनः श्रुत्वा शेषं शम्भुमुखात् पुनरप्यः पार्वती एतत्कवचं माहात्म्यं वद विस्तरतो मम कुत्र केन कदा जाप्यं कियज्जाप्यं कथं उवाच शम्भुस्तत्सर्वं पार्वत्या निविजोदितं शृणु पार्वती वक्ष्यामि समाहितमनाविलं धर्मार्थकाममोक्षाणाम् इदमेव परायणम् इत्यश्वरथपादादि सर्वेश्वर्यप्रदायकम् पुत्रमित्रकलात्रादि सर्वसन्तोषसाधनं वेदशास्त्रादिविद्यानां निधानं परमं हि तथा सङ्गीतशास्त्रसाहित्य सकवित्वविधायकं बुद्धिविद्यास्मृतिप्रज्ञां
अतिप्रौढप्रदायकं सर्वसन्तोषकरणं सर्वदुःखनिवारणं शत्रुसंहारकं शीघ्रं यशकीर्तिविवर्धनम् अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मत्तक्षरोरागाश्च विशन्त्योर्यमहोरगाः अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मातक्षरोरागाश्च विशन्त्योर्यमहोगराः अष्टादशगुष्टानि गुल्मानि अष्टविधान्यपि अशीवार्ताररोगांश्च चत्वारिंशत्पेतिकाः विशन्तिष्मेषरोगांश्च क्षयचातुर्दतायतः मन्त्रयन्त्रकदोराज्ञात् कल्पतन्त्रानिर्मिताः ब्रह्मराक्षसवेताल कुष्माण्डादिग्रहोद्भवाः सङ्ग्रागदेशकालास्तान् तापत्रयसंस्थिताः नवग्रहसमुद्भूता महापातकसम्भवाः सर्वे रोगा प्रणश्यन्ति सहस्रात् वर्तनात् ध्रुवम् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुत्वहि अपमृत्युर्वज भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रभवे भवेत् आयुद्वहेत अपमृत्युर्जयो भवेत् आयुतात्रितयाच्चैव खेचरत्वं प्रजायते सहस्रायुतवर्त्वात् सर्वकार्याणि साधयेत लक्षावृत्त्या कार्यसिद्धि भवेत्येन संशयः वृषवृक्षस्य मूलेषु तिष्ठन् वै दक्षिणामुखः कुरुते मासमात्रेण वैरिणं विकलेन्द्रियम् औदुम्बरतयोर्मूले वृद्धिकामितजाप्यते श्रीवृक्षमूले श्रीकामे त्रिदेशान्तिकर्मणि ओजस्कामो अश्वत्थमूले श्रीकामे सहकारके ज्ञानार्थी तुलसीमूले गर्भगृहे सुरार्धिभिः धनार्थीभिरस्तु क्षुप्रेद्रे पशून् कामे तिष्ठगोष्ठते देवालये सर्वकामे तथा काले सर्वदर्शितं नाभिमात्रे जले स्थित्वा भानु औलोक्यजो जपेत युद्धे वा शास्त्रवादे वा सहस्रेण जयो भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रे कवचं पठेत ज्वरा अपस्मार कुष्ठादि तापज्वरनिवारणं यत्र यस्तास्थिरं यद्य प्रसन्नं तनिवर्तते तेन तत्र हि जप्तव्यं ततः सिद्धिर्भवेत् ध्रुवम् अयुक्तान् हि शिवो गोजेर्रहस्यं परमं शुभं यः कटेत् वज्रकवचं दत्तात्रेयो समे भवेत् एवं शिवेन कथितं हिमत्सोऽसूतप्रोक्तकम् दलादमुनये अत्रे सुतेने पूर्वजः कोऽपि अपि वज्रकवचं पठति इह लोके दत्तोमश्नारति योगेश्वराश्चिराजयुः द्रां दत्तात्रेयाय नमो नमः। ॐ द्रां द्रीं श्रीं सौः ॐ क्लां क्लूं क्लीं क्लौं क्लः श्रीद्रां दत्तात्रेयाय नमो नमः। ॐ दत्तात्रेय शिरः पातु सहस्राब्देषु संस्थितः भालं पातु अनुसूयया यचन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंसं द्विदलप्रद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मिकः श्रुतिः नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तष्टौ पातु धार्मिकः कपोलावित्रभः पातु पातु आशेषं ममात्मवित् स्वारात्मा षोडशाराब्ज स्थितसात्मा अवताद्गलम् स्कन्दो चन्द्रानुजः पातु भुजो पातु कृताधिपुः जत्रुणी शत्रुजितः पातु पातु वक्षस्थलं हरिः कादिकाण्ठ द्वादशार पद्मगो मरुदात्मनः योगेश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरि पार्श्ववर्ती पातु पार्श्वस्थितस्मृतः हठयोगादियोगज्ञ कुक्षे पातु कृपानिधिः डकारादि फकारान्त दशार सरसीरुहे
नाभिस्थले वर्तमानो नाभिं बन्ध्यात्मकोऽवतु वह्नि तत्त्वमजो योगे रक्षतान्मणिपूरकम् कटिं कटिस्थ ब्रह्माण्ड वासुदेवात्मकोऽवतु बकारादे लकारान्त षट्पत्राबुजबोधकः जलतत्त्वमजो योगे स्वाधिष्ठानं ममावतु सिद्धासनसमासीन उरु सिद्धश्वरोऽवतु वादिशान्त चतुष्पत्र रसोरुह निबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रहे पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पातु अवधूतेन्द्र पातवघ्रिं तीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः चर्मचर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मज्जा मज्जात्मकोऽवतु अस्थिनेस्थिरधिः पायान् मेधां मेधां प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिम् अहङ्कारं हृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीश पातु ज्ञानेन्द्रियाण्यजः बन्धूनाबन्धुकत्तमपायात् शत्रुभ्यः पातु शत्रुजत ग्रहारावधनक्षेत्र पुत्रादीन् शङ्करोऽवतु भार्यां प्रकृविदः पातु पश्वादीन् पाशुषार्भृत प्राणान् पातु प्रधानज्ञो भक्षादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पातु अग्नेयां मखात्मकः याम्या धर्मात्मकः पातु नैऋत्यां सर्ववैर्हृत वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कुबेर्यां धनतः पातु पातु ईशान्यां महागुरुः ऊर्ध्वं पातु महासिद्ध पातु अधस्ता जटाधरः रक्षाहीनं तुजस्थानं रक्षतु आदिमुनीश्वरः एतन्मे वज्रकवचं यः पठे शृणुयादपि वज्रकाय चिरञ्जीवी दत्तात्रेयो महद्भुवम् त्यागे भोगे महायोगे सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोर्यवर्तते इक्तत्वान्तर्दते योगे दत्तात्रेयो दिगम्बरः दलादलोऽपि दब्जपत्वा जिन्मुक्तः स वर्तते भिल्लो दूरश्रवा नाम तदानीं श्रुतिवानिदं सख्युर्त्वमन्नमात्रेण वज्राङ्गो भवदप्स्यसो इदित्तवज्रकवचं दत्तात्रेयस्य योगिनः श्रुत्वा शेषं शम्भुमुखात् पुनरप्यः पार्वती एतत् कवचं महात्म्यं वद विस्तरतो मम कुत्र केन कदा जाप्यं कियज्जाप्यं कथं उवाच शम्भुस्तत्सर्वं पार्वत्या निविजोदितं शृणु पार्वती वक्ष्यामि समाहितमनाविलं धर्मार्थकाममोक्षाणाम् इदमेव परायणम् इत्यश्वरथपादादि सर्वेश्वर्यप्रदायकम् पुत्रमित्रकलात्रादि सर्वसन्तोषसाधनं वेदशास्त्रादिविद्यानां निधानं परमं हि तथा सङ्गीतशास्त्रसाहित्य सकवित्वविधायकं बुद्धिविद्यास्मृतिप्रज्ञाम् अतिप्रौढप्रदायकं सर्वसन्तोषकरणं सर्वदुःखनिवारणं शत्रुसंहारकं शीघ्रं यशकीर्तिविवर्धनम् अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मत्तक्षरो रागाश्च विशन्त्योर्यमहोरगाः अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मातक्षरो रागाश्च विशन्त्योर्यमहोगराः अष्टादशकुष्ठानि गुल्मानि अष्टविधान्यपि अशीवार्ताररोगांश्च चत्वारिंशत्पेतिकाः विशन्तिष्मेषरोगांश्च क्षयचातुर्दतायतः मन्त्रयन्त्रकुतोराज्ञात् कल्पतन्त्रानिर्मिताः ब्रह्मराक्षसवेताल
कुष्माण्डादिग्रहोद्भवाः सङ्ग्रागदेशकालास्तान् तापत्रयसंस्थिताः नवग्रहसमुद्भूता महापातकसम्भवाः सर्वे रोगा प्रणश्यन्ति सहस्रात् वर्तनात् ध्रुवम् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुत्वहि अपमृत्युर्वज भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रभवे भवेत् आयुद्वहेत अपमृत्युर्जजो भवेत् आयुतात्रितजाच्चैव खेचरत्वं प्रजायते सहस्रायुतवर्त्वात् सर्वकार्याणि साधयेत लक्षावृत्त्या कार्यसिद्धि भवेत्येन संशयः वृषवृक्षस्य मूलेषु तिष्ठन् वै दक्षिणामुखः कुरुते मासमात्रेण वैरिणं विकलेन्द्रियम् औदुम्बरतयोर्मूले वृद्धिकामितजाप्यते श्रीवृक्षमूले श्रीकामे त्रिदेशान्तिकर्मणि ओजस्कामो अश्वत्थमूले श्रीकामे सहकारके ज्ञानार्थी तुलसीमूले गर्भगृहे सुरार्धिभिः धनार्थीभिरस्तु क्षुप्रेद्रे पशून् कामे तिष्ठगोष्ठते देवालये सर्वकामे तथा काले सर्वदर्शितं नाभिमात्रे जले स्थित्वा भानु औलक्यजो जपेत युद्धे वा शास्त्रवादे वा सहस्रेण जजो भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रे कवचं पठेत ज्वरा अपस्मार कुष्ठादि तापज्वरनिवारणं यत्र यस्ता स्थिरं यद्य प्रसन्नं तनिवर्तते तेन तत्र हि जप्तव्यं ततः सिद्धिर्भवेत् ध्रुवम् अयुक्तान् हि शिवो गोजेर्रहस्यं परमं शुभं यः कटेत् वज्रकवचं दत्तात्रेयो समे भवेत् एवं शिवेन कथितं हिमत्सोऽसौतप्रोक्तकम् दलादमुनये अत्रे सुतेने पूर्वजः कोऽपि अपि वज्रकवचं पठति इह लोके दत्तोमश्नारति योगेश्वराश्चिराजयुः द्रां दत्तात्रेयाय नमो नमः। ॐ द्रां द्रीं श्रीं सौः ॐ क्लां क्लूं क्लीं क्लौं क्लः श्रीद्रां दत्तात्रेयाय नमो नमः। ॐ दत्तात्रेय शिरः पातु सहस्राब्देषु संस्थितः भालं पातु अनुसूयया यचन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंसं द्विदलप्रद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मिकः श्रुतिः नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तष्टौ पातु धार्मिकः कपोलावित्रभः पातु पातु आशेषं ममात्मवित् स्वारात्मा षोडशाराब्ज स्थितसात्मा अवताद्गलम् स्कन्दो चन्द्रानुजः पातु भुजो पातु कृतादिभुः जत्रुणी शत्रुजितः पातु पातु वक्षस्थलं हरिः कादिकाण्ठ द्वादशार पद्मगो मरुदात्मनः योगेश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरे पार्श्ववर्ती पातु पार्श्वस्थितस्मृतः हठयोगादियोगज्ञ कुक्षे पातु कृपानिधिः डकारादि फकारान्त दशार सरसीरुहे नाभिस्थले वर्तमानो नाभिं बन्ध्यात्मकोऽवतु वह्नि तत्त्वमजो योगे रक्षतान्मणिपूरकम् कटिं कटिस्थ ब्रह्माण्ड वासुदेवात्मकोऽवतु बकारादि लकारान्त षट्पत्राबुजबोधकः जलतत्त्वमजो योगे स्वाधिष्ठानं ममावतु सिद्धासनसमासीन उरु सिद्धेश्वरोऽवतु वादिशान्त चतुष्पत्र रसोरुह निबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रहे पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पातु अवधूतेन्द्र
पातवघ्रीं तीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः चर्मचर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मज्जां मज्जात्मकोऽवतु अस्थिनेस्तिरधिः पायान् मेधां मेधां प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिम् अहङ्कारं हृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीश पातु ज्ञानेन्द्रियाण्यजः बन्धूनाबन्धुकत्तमपायात् शत्रुभ्यः पातु शत्रुजत ग्रहारावधनक्षेत्र पुत्रादीन् शङ्करोऽवतु भार्यां प्रकृविदः पातु पश्वादीन् पाशुषार्भृत प्राणान् पातु प्रधानज्ञो भक्षादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पातु अग्नेयां मखात्मकः याम्या धर्मात्मकः पातु नैऋत्यां सर्ववैर्हृत वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कुबेर्यां धनतः पातु पातु ईशान्यां महागुरुः ऊर्ध्वं पातु महासिद्ध पातु अधस्ता जटाधरः रक्षाहीनं तुजस्थानं रक्षतु आदिमुनीश्वरः एतन्मे वज्रकवचं यः पठे शृणुयादपि वज्रकाय चिरञ्जीवी दत्तात्रेयो महद्भुवम् त्यागे भोगे महायोगे सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोर्यवर्तते युक्तत्वान्तर्दते योगे दत्तात्रेयो दिगम्बरः दलादलोऽपि दब्जपत्वा जिन्मुक्तः स वर्तते भिल्लो दूरश्रवा नाम तदानीं श्रुतिवानिदं सख्युर्त्वमन्नमात्रेण वज्राङ्गो भवदप्स्यसो इदित्तवज्रकवचं दत्तात्रेयस्य योगिनः श्रुत्वा शेषं शम्भुमुखात् पुनरप्यः पार्वती एतत्कवचं माहात्म्यं वद विस्तरतो मम कुत्र केन कदा जाप्यं कियज्जाप्यं कथं उवाच शम्भुस्तत्सर्वं पार्वत्या निविजोदितं शृणु पार्वती वक्ष्यामि समाहितमनाविलं धर्मार्थकाममोक्षाणाम् इदमेव परायणम् इत्यश्वरथपादादि सर्वेश्वर्यप्रदायकं पुत्रमित्रकलात्रादि सर्वसन्तोषसाधनं वेदशास्त्रादिविद्यानां निधानं परमं हि तथा सङ्गीतशास्त्रसाहित्य सकवित्वविधायकं बुद्धिविद्यास्मृतिप्रज्ञाम् अतिप्रौढप्रदायकं सर्वसन्तोषकरणं सर्वदुःखनिवारणं शत्रुसंहारकं शीघ्रं यशकीर्तिविवर्धनम् अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मत्तक्षरो रागाश्च विशन्त्योर्यमहोरगाः अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मातक्षरो रागाश्च विशन्त्योर्यमहोगराः अष्टादशगुष्टानि गुल्मानि अष्टविधान्यपि अशीवार्ताररोगांश्च चत्वारिंशत्पेतिकाः विशन्तिष्मेषरोगांश्च क्षयचातुर्दतायतः मन्त्रयन्त्रकदोराज्ञात् कल्पतन्त्रानिर्मिताः ब्रह्मराक्षसवेताल कुष्माण्डादिग्रहोद्भवाः सङ्ग्रागदेशकालास्तान् तापत्रयसंस्थिताः नवग्रहसमुद्भूता महापातकसम्भवाः सर्वे रोगा प्रणश्यन्ति सहस्रात् ध्रुवम् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुत्वहि अपमृत्युर्वज भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रभवे भवेत् आयुद्वहेत अपामृत्युर्जयो भवेत् आयुतात्रिदयाच्चैव खेचरत्वं प्रजायते सहस्रायुतवर्त्वात् सर्वकार्याणि साधयेत् लक्षावृत्त्या कार्यसिद्धि भवेत्येन संशयः वृषवृक्षस्य मूलेषु तिष्ठन् वै दक्षिणामुखः
कुरुते मासमात्रेण वैरिणं विकलेन्द्रियम् औदुम्बरतयोर्मूले वृद्धिकामितजाप्यते श्रीवृक्षमूले श्रीकामे त्रिदेशान्तिकर्मणि ओजस्कामो अश्वत्थमूले श्रीकामे सहकारके ज्ञानार्थी तुलसीमूले गर्भगृहे सुरार्धिभिः धनार्थिभिरस्तु क्षुप्रेद्रे पशून् कामे तिष्ठगोष्ठते देवालये सर्वकामे तथा काले सर्वदर्शितं नाभिमात्रे जले स्थित्वा भानु औलक्यजो जपेत युद्धे वा शास्त्रवादे वा सहस्रेण जजो भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रे कवचं पठेत ज्वरा अपस्मार कुष्ठादि तापज्वरनिवारणं यत्र यस्ता स्थिरं यद्य प्रसन्नं तनिवर्तते तेन तत्र हि जप्तव्यं ततः सिद्धिर्भवेत् ध्रुवम् अयुक्तान् हि शिवो गोजेर्रहस्यं परमं शुभं यः कटेत् वज्रकवचं दत्तात्रेयो समे भवेत् एवं शिवेन कथितं हिमत्सोऽसूत प्रोक्तकम् दलादमुनये अत्रे सुतेने पूर्वजः कोऽपि अपि वज्रकवचं पठति इह लोके दत्तोमश्नारति योगेश्वराश्चिराजयुः द्रां दत्तात्रेयाय नमो नमः। ॐ द्रां द्रीं श्रीं सौः ॐ क्लां क्लूं क्लीं क्लौं क्लः श्रीद्रां दत्तात्रेयाय नमो नमः। ॐ दत्तात्रेय शिरः पातु सहस्राब्देषु संस्थितः भालं पातु अनुसूयया यचन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंसं द्विदलप्रद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मिकः श्रुतिः नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तष्टौ पातु धार्मिकः कपोलावित्रभः पातु पातु आशेषं ममात्मवित् स्वारात्मा षोडशाराब्ज स्थितसात्मा अवताद्गलम् स्कन्दो चन्द्रानुजः पातु भुजो पातु कृताधिपुः जत्रुणी शत्रुजितः पातु पातु वक्षस्थलं हरिः कादिकाण्ठद्वादशार पद्मघो मरुदात्मनः योगेश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरे पार्श्ववर्ती पातु पार्श्वस्थितस्मृतः हठयोगादियोगज्ञ कुक्षे पातु कृपानिधिः डकारादे फकारान्त दशार सरसीरुहे नाभिस्थले वर्तमानो नाभिं बन्ध्यात्मकोऽवतु वह्नि तत्त्वमजो योगे रक्षतान्मणिपूरकम् कटिं कटिस्थ ब्रह्माण्ड वासुदेवात्मकोऽवतु बकारादे लकारान्त षट्पत्राबुजबोधकः जलतत्त्वमजो योगे स्वाधिष्ठानं ममावतु सिद्धासनसमासीन उरु सिद्धश्वरोऽवतु वादिशान्त चतुष्पत्र रसोरूहनिबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रहे पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पातु अवधूतेन्द्र पातवघ्रिं तीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः चर्मचर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मज्जा मज्जात्मकोऽवतु अस्थिने स्थिरधिः पायान् मेधां मेधां प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिम् अहङ्कारं हृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीश पातु ज्ञानेन्द्रियाण्यजः बन्धूना बन्धुकत्तमपायात् शत्रुभ्यः पातु शत्रुजत ग्रहारावधनक्षेत्र पुत्रादीन् शङ्करोऽवतु भार्यां प्रकृविदः पातु पश्वादीन् पाशुषार्भृत
प्राणान् पातु प्रधानज्ञो भक्षादीन पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पातु अग्नेयां मखात्मकः याम्या धर्मात्मकः पातु नैऋत्यां सर्ववैर्हृत वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कुबेर्यां धनतः पातु ईशान्यां महागुरुः ऊर्ध्वं पातु महासिद्ध पातु अधस्ता जटाधरः रक्षाहीनं तुजस्थानं रक्षतु आदिमुनीश्वरः एतन्मे वज्रकवचं यः पठे शृणुयादपि वज्रकाय चिरञ्जीवी दत्तात्रेयो महद्भुवम् त्यागे भोगे महायोगे सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोर्यवर्तते इक्तत्वान्तर्दते योगे दत्तात्रेयो दिगम्बरः दलादलोऽपि दब्जपत्वा जिन्मुक्तः स वर्तते भिल्लो दूरश्रवा नाम तदानीं श्रुतिवानिदम् सखृत्वमन्नमात्रेण वज्राङ्गो भवदप्स्यसो इदित्तवज्रकवचं दत्तात्रेयस्य योगिनः श्रुत्वा शेषं शम्भुमुखात् पुनरप्यः पार्वती एतत् कवचं माहात्म्यं वद विस्तरतो मम कुत्र केन कदा जाप्यं कियज्जाप्यं कथम् उवाच शम्भुस्तत्सर्वं पार्वत्या निविजोदितं शृणु पार्वती वक्ष्यामि समाहितमनाविलं धर्मार्थकाममोक्षाणाम् इदमेव परायणम् इत्यश्वरथपादादि सर्वेश्वर्यप्रदायकम् पुत्रमित्रकलात्रादि सर्वसन्तोषसाधनं वेदशास्त्रादिविद्यानां निधानं परमं हि तथा सङ्गीतशास्त्रसाहित्य सकवित्वविधायकं बुद्धिविद्यास्मृतिप्रज्ञाम् अतिप्रौढप्रदायकं सर्वसन्तोषकरणं सर्वदुःखनिवारणं शत्रुसंहारकं शीघ्रं यशकीर्तिविवर्धनम् अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मत्तक्षरोरागाश्च विशन्त्योर्यमहोरगाः अष्टसङ्ख्यामहारोगात् सन्निपातत्रयोदशः षण्मातक्षरोरागाश्च विशन्त्योर्यमहोगराः अष्टादशकुष्ठानि गुल्मानि अष्टविधान्यपि अशीवार्ताररोगांश्च चत्वारिंशत्पेतिकाः विशन्तिष्मेषरोगांश्च क्षयचातुर्दतायतः मन्त्रयन्त्रकदोराज्ञात् कल्पतन्त्रानिर्मिताः ब्रह्मराक्षसवेताल कुष्माण्डादिग्रहोद्भवाः सङ्ग्रागदेशकालास्तान् तापत्रयसंस्थिताः नवग्रहसमुद्भूता महापातकसम्भवाः सर्वे रोगा प्रणश्यन्ति सहस्रात् वर्तनात् ध्रुवम् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुत्वहि अपमृत्युर्वज भवेत् आयुतावृत्तिमात्रेण वन्ध्या पुत्रभवे भवेत् आयुद्वहेत अपमृत्युर्जयो भवेत् आयुतात्रितजाच्चैव खेचरत्वं प्रजायते सहस्रायुतवर्त्वात् सर्वकार्याणि साधयेत लक्षावृत्त्या कार्यसिद्धि भवेत्येन संशयः वृषवृक्षस्य मूलेषु तिष्ठन् वै दक्षिणामुखः कुरुते मासमात्रेण वैरिणं विकलेन्द्रियम् औदुम्बरतयोर्मूले वृद्धिकामितजाप्यते श्रीवृक्षमूले श्रीकामे त्रिदेशान्तिकर्मणि ओजस्कामो अश्वत्थमूले श्रीकामे सहकारके ज्ञानार्थी तुलसीमूले गर्भगृहे सुरार्धिभिः धनार्थीभिरस्तु क्षुप्रेद्रे पशून् कामे तिष्ठगोष्ठते देवालये सर्वकामे तथा काले सर्वदर्शितं नाभिमात्रे जले स्थित्वा भानु औलोक्यजो जपेत युद्धे वा शास्त्रवादे वा सहस्रेण जयो भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रे कवचं पठेत ज्वरा अपस्मार कुष्ठादि तापज्वरनिवारणं यत्र यस्ता स्थिरं यद्य प्रसन्नं तनिवर्तते तेन तत्र हि जप्तव्यं ततः सिद्धिर्भवेत् ध्रुवम्
अयुक्तान् हि शिवो गोजेर्रहस्यं परमं शुभं यः कटेत् वज्रकवचं दत्तात्रेयो समे भवेद एवं शिवेन कथितं हिमत्सोऽसूतप्रोक्तकम् दलादमुनये अत्रे सुतेने पूर्वजः कोऽपि अपि वज्रकवचं पठति इह लोके दत्तोमश्नारते योगेश्वराश्चिराजयुः द्रां दत्तात्रेयाय नमो नमः।